ఓం అస్య శ్రీరామరక్షాస్తోత్రమంత్రస్య బుధకౌశిక ఋషిః శ్రీసీతారామచంద్రో దేవత అనుష్టుప్ఛందః సీతాశక్తిః శ్రీమాన్ హనుమాన్ కీలకం శ్రీరామచంద్ర ప్రీత్యర్థే రామరక్షాస్తోత్ర జపే వినియోగః ధ్యాయేదాజానుబాహుం ధృతశరధనుషం బద్ధపద్మాసనస్థం పీతం వాసోవసానాం నవకమలదళస్పర్ధినేత్రం ప్రసన్నం వామాంకారూఢసీతాముఖ కమలమిళల్లోచనం నీరదాభం నానలంకారదీప్తం దధతమరుజటామండలం రామచంద్రం రామచంద్రం చరితం రఘునాథస్య శతకోటి ప్రవిస్తరం ఏకైకమక్షరం పుంసాం మహాపాతకనాశనం ధ్యాత్వా నీలోత్పలశ్యామం రామం రాజీవలోచనం జానకీ లక్ష్మణోపేతం జటామకుటమండితం శాసితూణధనుర్బాణ పాణిం నక్తాంచరాంతకం స్వలీలయా జగత్రాతు మావిర్భూతమజం విభుం రామరక్షాం పఠేత్ ప్రాజ్ఞ పాపగ్నిం సర్వకామదాం శిరో మే రాఘవ పాతు పాలం దశరథాత్మజః కౌసల్యో దృశౌ పాతు విశ్వామిత్రప్రియకృతి ఘ్రాణం పాతు మఖత్రాత ముఖం సౌమిత్రివత్సలః జిహ్వాం విద్యానిధిః పాతు కంఠం భరతవందితః స్కందౌ దివ్యాయుధః పాతు భుజౌ భగ్నేశకార్ముకః करौ सीतापतिः पातु हृदयं जामदगृहजित् मध्यं पातु करध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशकटी पातु सग्दिनी हनुमत्प्रभु ऊरु रघुत्तम पातु रक्षकुल विनाशकृत् जानुनी सेतु कृत्पातु जङ्घे दशमुखान्तकः पादौ विभीषणश्रीधः पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षां यः सुकृती पठेत् सचिराय सुखी पुत्री विजयी विनयी भवेत् पाताल भूतल व्योमचारिण चद्मचारिणः न द्रष्टुमपि सक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापै भुक्तिं मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयत्तस्य करस्था सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताजः सर्वत्र लभते जयमङ्गलम्
आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् पात्रः प्रबुद्धो बुधकौशिकः आरामकल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रीलोकानां रामः श्रीमान् सनः प्रभुः तरुणारूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चीराकृष्णाञ्जिनाम्बरौ फलमालसिनौ दातौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्थ्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्तानां श्रेष्ठा सर्वधनुष्मतां रक्षकुलनिहन्तारौ त्रायेतां नो रघोत्तमौ आत्तसज्जधनुषा विगस्पृशा वक्षया सुगनिशङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मण व्रगतः पदि सदैव गच्छताम् सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन्मनोराधन्नश्च रामः पातु स लक्ष्मणः रामो दाशरथशूरो लक्ष्मणानुचरो बली काकुत्स्थपुरुषः पूर्णः कौसल्येयो रघोत्तमः नानाराक्षसवीरशूरनिधने धीरं महानायकं कौसल्यतनयं पवित्रचरितं वन्दे बुधश्यामलं दैत्यानां नाशनार्थं करधृतधनुषं शिष्टरक्षार्थपाणिम् योगीनां मानसेन्दुमुख कमलदयावीक्षणं भक्तबन्धुं वेदान्तवेद्यो यज्ञेश पुराणपुरुषोत्तमः जानकीवल्लभ श्रीमानप्रमेयपराक्रमः इत्येतानि जपे नित्यं मद्भक्तश्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वादलश्यामं पद्माक्षं पीतवासनं स्तुवन्ति नाम विद्धिव्यै नते संसारिणो नराः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्सं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रसत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिम् रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताय पतये नमः। श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम। श्रीरामचन्द्रचरणौ मनसा स्मरामि
श्रीरामचन्द्रचरणौ वचसा गृह्णामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुः नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणे यस्य वामे च जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भर्जनं भवबीजानां मार्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रामेशं भजे रमेणाभिहत निशाचरचमू रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्याद्यो सत्पृहं रामे चित्तलयः सदा भवतु मे भो रामा मामुद्धरम् श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने इति श्रीरामरक्षास्तोत्रं सम्पूर्णम्।